भूतनाथ महादेव कवचं तस्य मे वद। गुरुदेवस्य देवेश साक्षात् ब्रह्मस्वरूपिणः। अथा ते कथयामीशे कवचं मोक्षदायकं। यस्य ज्ञानं विना देवी न सिद्धिर्न च सद्गतिः। ब्रह्मादयोऽपि गिरिजे सर्वत्र जैनस्मृताः। अस्य प्रसादात् सकला वेदागमपुरःसराः। कवचस्यास्य देवेशी ऋषिर्विष्णुरुदाहृतः। छन्दो विराट् देवता च गुरुदेवः स्वयं शिवः। चतुर्वर्गे ज्ञानमार्गे विनियोगः प्रकीर्तितः। सहस्रारे महापद्मे कर्पूरधवलो गुरुः। वामोरुस्थितशक्तिर्यः सर्वत्र परिरक्षतु। परमाख्यो गुरुः पातु शिरसं मम वल्लभे। परापराख्यो नासाम्ये परमेष्ठी मुखं सदा। कण्ठं मम सदा पातु प्रह्लादानन्दनाथकः। बाहुद्वौ सनकानन्दः कुमारानन्द एव च। वसिष्ठानन्दनाथश्च हृदयं पातु सर्वदा। क्रोधानन्दः कटिं पातु सुखानन्दः पदं मम। ध्यानानन्दश्च सर्वाङ्गं बोधानन्दश्च कानने। सर्वत्र गुरवः पान्तु सर्वे ईश्वररूपिणः। इति ते कथितं भद्रे कवचं परमं शिवे। भक्तिहीने दुराचारे दत्वैतन्मृत्युमाप्नुयात्। अस्यैव पठनात् देवी धारणाच्छ्रवणात् प्रिये। जायते मन्त्रसिद्धिश्च किमन्यत् कथयामि ते। कण्ठे वा दक्षिणे बाहौ शिखायां वीरवन्दिते। धारणान्नाशयेत् पापं गङ्गायां कल्मषं यथा। इदं कवचमज्ञात्वा यदि मन्त्रं जपेत् प्रिये। तत्सर्वं निष्फलं कृत्वा गुरुर्याति सुनिश्चितं। शिवे रुष्टे गुरुस्त्राता गुरौ रुष्टे न कश्चन।